नमः मंगलनीराजनदर्शयामि मंगलानानन्तरं सिद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु नमस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनाभ्यो नमः मंगलनीराजनदर्शयामि मंगलानानन्तरं सिद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु नमस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं सिद्धाभ्यो नमः मंगलनीराजनदर्शयामि मंगलानानन्तरं सिद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु नमस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं सिद्धाभ्यो नमः मंगलनीराजनदर्शयामि मंगलानानन्तरं सिद्धा आगमनीयं नमस्पयामि सन्तश्रीरस्तु नमस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्त सन्मङ्गलानि भवन्तु यजमानस्य पितृदेवताभ्यो नमः मंगलनीराजनदर्शयामि नीराजनानन्तरं హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి. ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ మూవీస్ అన్ని అవైలబుల్ గా ఉన్నాయి. Please download Hit TV app. హిట్ టీవీ యాప్ హిట్ టీవీ యాప్ని ఫ్రీగా డౌన్లోడ్ చేసుకోండి.